कश्चित् पुरा मन्त्रमुदीर्य गायत्री इति प्रसिद्धं दितिचोरुणाख्यः चिराय कृत्वा तप आत्मयोनेः प्रसादितादाप वरान् पूर्वान् स्त्रीपुंभिरस्त्रैश्च रणे द्विपादैः चतुष्पतैश्चाप्युभयात्मकैश्च अवध्यतां देवपराजयं च लब्ध्वा सदृप्तो दिवमाससाद रणे जिता दैत्यभयेन लोकपालैः सह स्वस्वपदानि हित्वा देवाधृता प्राप्य शिवं रिपूणां सम्यग्वदोपायमचिन्तयंश्च तथा भवत्काप्यशरीरिणी वाग् भजेत देवीं शुभमेव वस्यात् दैत्योरुणो वर्धयतीह गायत्र्युपासनेनात्मबलं त्वदृश्यम् यद्येष तं मन्त्रजपं जहाति स दुर्बलः साध्यवधोऽपि च स्यात् एवं निशम्य त्रिदशैः प्रहृष्टैः अभ्यर्थितो देवगुरुप्रतस्ते स प्राप दैत्यं यतिरूपधारी प्रत्युद्गतो मन्त्रजपातिसक्तं स्मितार्द्रमूचे कुशली स बन्धु मित्रो भवान् किं जगदेकवीर दैत्यस्य ते मन्त्रजपेन किं यो नूनं बलिष्ठं त्वबलं करोति येनैव देवा अबलारणेषु त्वया जितास्त्वं स्वहितं कुरुष्व सन्न्यासिनो मन्त्रजपेन राग द्वेषातिजेतुं सततं यतन्ते न त्वं यतिर्नापि मुमुक्षुरर्थ कामातिसक्तस्य जपेन किं ते एकं हि मन्त्रं समुपास्वहे द्वौ तेनासि मित्रं मम तद् वदामि मन्त्रश्च मे मुक्तिद एव तुभ्यं वृद्धिं न तद्यातयमित्यवेहि बृहस्पतावेव मुदीर्य याते सत्यं तदुक्तं दितिजो विचिन्त्य क्रमाज्जहौ मन्त्रजपं सदा हि मूढपरप्रोक्तविनेयबुद्धिः एवं गुरौ कुर्वति दैत्यभीतैः कृत्वा तपो योगजपाद्वरादि जाम्बूनदेश्वर्यमरैस्तुता त्वं प्रसादिता प्रादुरभूः कृपार्द्रा त्वद्देहजातैर्भ्रमरैरणन्तैर्दैत्यस्य सैन्यो विफलास्त्रशस्त्रः दष्टो हतस्त्वं च नुतिप्रसन्ना पश्यत्सु देवेषु तिरोहिता भूः स्वदेहतो वै भ्रमरान्विधात्री त्वं भ्रामरीति प्रथिता जगत्सु अहो विचित्रास्तव देवी लीलाः नमो नमस्ते भुवनेशि मातः।